वक्रतुंड महाकाय कोटिसूर्य समप्रभ निर्विघ्नं मे देव सर्वकार्येषु सर्वदा विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वर सरस्वतीं प्रणम्य तु सर्वकार्यार्थसिद्धये कार्यार्थसिद्धये। अस्तु। अहं भुवनेश लक्ष्यकर्मा भागं प्रार्थयामि। हे मंत्रं कारयतु। भुवनेश महा धन्यवाद नमो नमः। धन्यवाद महोदय। आम् संस्कृत ध्येयमन्त्रः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृत मातरम्। संस्कृतस्य प्रसाराय नेजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृत मातरम्। संस्कृतस्य कृते जीवन संस्कृतस्य कृते यजन आत्मानमाहुतं मन्ये वन्दे संस्कृत मातरम्। सर्वेभ्यो नमो नमः। अस्तु। धन्यवादः महोदयः। वयं सर्वे एकं लघुतमं गीतं सर्वप्रथमं शृणुमः, तत्पश्चात् कक्षायां पठिष्यामः। अस्तु, सर्वे ध्यानपूर्वकं शृण्वन्तु। मेघो वर्षति प्रवहति नीरम् मेघो वर्षति
अस्तु, भवन्तः सर्वे गीतं श्रुतवन्तः, गीतस्य अर्थमपि ज्ञातवन्तः। मेघो वर्षति प्रवहति नीरं। मेघः वर्षति, जलं प्रवहति। गोष्ठमित्युक्ते गोशाला। गतदिवसे वयम् एकवचनस्य बहुवचनस्य अभ्यासं कृतवन्तः। अद्य एकवारं पुनः किञ्चित् अभ्यासं कृत्वा वयम् अग्रे चलिष्यामः। मम ध्वनिः सम्यक्तया श्रूयते वा? मेरी आवाज़ आ रही है आप सभी? आम महोदय। आम्। अस्तु, भवन्तः सर्वे बहु धन्यवादस्य पात्राः, यत् इदानीम् अत्यन्तमपि बहूनि मित्राणि तु सर्वं त्यक्त्वा गतवन्तः। अस्तु, गतदिवसे वयं सर्वप्रथमम् एकवचनस्य बहुवचनस्य च अभ्यासं कृतवन्तः। सः बालकः, ते बालकाः, सः ते, सः शिक्षकः, ते शिक्षकाः, एषः बालकः, एते बालकाः, सः ते, एषः एते। तत्पश्चात् साः, सा ताः, सा महिला, ताः महिलाः, एषा महिला, एताः महिलाः, एषा एताः, स्त्रीलिङ्ग मध्ये। तत्पश्चात् तत् फलं तानि फलानि, तत् पुष्पं तानि पुष्पाणि, एतत् पुष्पं एतानि पुष्पाणि, एतत् फलं एतानि फलानि। नपुंसक। एतेषां वयं गतदिवसे अपि अभ्यासं कृतवन्तः, भवन्तः सर्वे सम्यक् रूपेण ज्ञातवन्तः। कः बालकः, के बालकाः, कः एकवचनं, के बहुवचनं, का बालिका, काः बालिकाः, किं फलं, कानि फलानि, भवान् छात्रः, भवन्तः छात्राः, भवान् भवन्तः, भवती छात्रा, भवत्यः छात्राः, भवती यः, अहं शिक्षकः, अहं छात्रः, वयं छात्राः, अहं वयम्। अस्ति सन्ति, आरक्षकः अस्ति, आरक्षकाः सन्ति, कः अस्ति, आरक्षकः अस्ति, के सन्ति, आरक्षकाः सन्ति। आरक्षकाः सन्ति। अस्तु, महिला जननी अस्ति, जनन्यः सन्ति, पुत्री अस्ति, पुत्र्यः सन्ति, का अस्ति, पुत्री अस्ति, काः सन्ति, पुत्र्यः सन्ति। पुत्र्यः सन्ति। अस्तु, अस्ति सन्ति, सन्ति। अस्ति सन्ति, छात्रः अस्ति, छात्राः सन्ति, महिला अस्ति, महिलाः सन्ति। तत्पश्चात् वयं गतदिवसे कति अस्य अव्ययपदस्य अपि अभ्यासं कृतवन्तः। वेद्याः, कति वेद्याः, पञ्चवैद्याः, स्यूताः, पञ्चवैद्याः सन्ति। अष्टस्यूताः। इदानीम् अहम् उत्तरं वदामि, भवन्तः प्रश्नं कुर्वन्तु। अस्तु, स्यूताः, भवन्तः पृच्छन्तु कति स्यूताः इति। कति स्यूताः सन्ति? अष्टस्यूताः सन्ति। पृच्छन्तु कति वृक्षाः सन्ति? अत्र कति वृक्षाः सन्ति? षड् वृक्षाः सन्ति। उत्तरम् अहं वदामि, भवन्तः प्रश्नं कुर्वन्तु। कक्षायां कति वृक्षाः सन्ति?
द्विचषकाः सन्ति द्विचषकाः सन्ति। अत्र षड्चषकाः सन्ति। उत्तमम्। अस्तु पुनः पृच्छन्तु। कति उत्पीठिकाः सन्ति? आम्, अत्र 5 उत्पीठिकाः सन्ति। कक्षायां कति बालकाः सन्ति? कक्षायां बहवः बालकाः सन्ति। इदानीं गणना नास्ति। कति अलमीराः सन्ति? 27 बालकाः सन्ति, 27 छात्राः सन्ति। इदानीं पृच्छन्तु समक्षे कपाटिकाः। कति कति कपाटिकाः सन्ति? आम्, अत्र 8 कपाटिकाः सन्ति। पृच्छन्तु। कति सिक्तिकाः सन्ति? सिक्थवर्तिकाः, सिक्थवर्तिकाः। अत्र 7 सिक्थवर्तिकाः सन्ति। पुनः कति पृच्छन्तु। स्थालिकाः कति स्थालिकाः सन्ति? अत्र कति षड्स्थालिकाः स्थालिकाः सन्ति? षड्स्थालिकाः सन्ति। कति अंकिन्याः कति सन्ति? लेखनी सन्ति? अस्तु, अत्र 10 कति अङ्कन्यः 10 अङ्कन्यः सन्ति। कति कति कूप्यः सन्ति? आम्, कति अत्र कूप्याः सन्ति? 7 कूप्यः सन्ति। कति कति द्रोण्याः द्रोण्याः सन्ति? द्रोण्यः 8 द्रोण्याः सन्ति। कति जंगम कति दूरवाण्यः सन्ति? अत्र कति दूरवाणी सन्ति? 5 दूरवाण्यः सन्ति। कति वस्त्राः सन्ति? वस्त्राणि, कति वस्त्राणि सन्ति? कति वस्त्राणि सन्ति? कति वस्त्राणि सन्ति? 8 वस्त्राणि सन्ति। कन्दुकं, कति कन्दुकानि सन्ति? कति कन्दुकानि 9 सन्ति? कन्दुकानि सन्ति। कति पुस्तकानि सन्ति? अत्र 7 पुस्तकानि सन्ति। कति छत्राणि सन्ति? 5 छत्राणि सन्ति। अस्तु, तो यदा वयं प्रश्नं पृच्छामः चेत् कति कति भवतः गृहे कति जनाः सन्ति, मासे कति दिवसाः भवन्ति, भवतः पार्श्वे कति रूप्यकाणि सन्ति। मम पार्श्वे एकमपि रूप्यकं नास्ति। ओम प्रकाश महोदय, भवतः पार्श्वे कति रूप्यकाणि सन्ति? ओम प्रकाश महोदय, आं सर्। कति रूप्यकाणि सन्ति? 7 रूप्यकाणि सन्ति। आम्, बहु उत्तमम्। अस्तु, एवं वयं पृच्छामः, एवं उत्तरं वदामः, भवन्तः ज्ञातवन्तः। इदानीम् अग्रे चलामः। युवकः गच्छति, युवकः गच्छति, गच्छति गच्छति युवकः किं करोति? युवकः गच्छति गच्छति। ध्यानपूर्वकं पश्यन्तु। गच्छति, गच्छन्ति, गच्छति, गच्छन्ति गच्छन्ति। महिला हसति, हसति हसति, हसन्ति, महिला हसन्ति हसति, हसन्ति। अस्तु, हसन्ति हाँ, अब इदानीं भवन्तः शृण्वन्तु। एक बार आप सभी सुनेंगे, फिर मैं जिससे पूछूंगा वही बोलेंगे। हसति, हसन्ति। क्रीडति, किं करोति? क्रीडति, क्रीडति, क्रीडन्ति, क्रीडन्ति, क्रीडति, क्रीडन्ति। नृत्यति, नर्तिका नृत्यति, नर्तिकाः नृत्यन्ति, नर्तिकाः नृत्यन्ति। नृत्यन्ति जलं पिबति, सिंहः किं करोति? सिंहः जलं पिबति। पिबन्ति, सिंहाः जलं पिबन्ति। पिबन्ति बालकः भोजनं खादति, बालकः भोजनं खादति। भोजनं खादन्ति, भोजनं खादन्ति, खादन्ति खादति, खादन्ति। पिबति, पिबन्ति। अस्तु, बालकः लिखति, बालकाः पिबन्ति लिखन्ति। एकवचनं बहुवचनम्। अस्तु,
आचार्य महोदय आचार्य कोचिंग क्लास इति न हाँ बालकः पश्यति आम् आम् आम्। बहुवचने किं भविष्यति बालकाः पश्यन्ति। बालकाः पश्यन्ति बहु उत्तमम् अंजलि कुशवाहा भगिनी बालकः वदति अंजलि कुशवाहा बालकाः वदन्ति। बालकाः वदन्ति बहु उत्तमम् भुवनेश महाभागः बालकः पृच्छति भुवनेश बालकाः पृच्छन्ति। बालकाः पृच्छन्ति बहु उत्तमम् धर्मेंद्र चौधरी महाभाग बालकः नयति बालकः नयति बहुवचने किं भविष्यति बालकः नृत्यति बालकः नयन्ति बालकाः नयन्ति भगिनी भवत्याः नाम किम् मम नाम आरती आरती अस्तु अस्तु धर्मेन्द्र चौधरी अत्र आरती भगिनी अस्ति आम् आरती नाम इति उक्त्वा पृच्छामि अग्रे अस्तु सरोज महाभाग बालकः त्यजति बालकाः त्यजन्ति। बालकाः त्यजन्ति अस्तु दुर्गेश महाभाग बालकः पतति बालकाः पतन्ति। बालकाः पतन्ति अत्र भवत्याः नाम किम् दुर्गेश जोशी। अस्तु दुर्गेश जोशी छात्रः अस्ति भवान् भवतः तो अत्र वयम् एकम् अभ्यासं कुर्मः भवन्तः द्रष्टुं शक्नुवन्ति अत्र दीर्घं करिष्यामि अत्र पश्यन्तु भवन्तः खादति बालकः खादति बालकाः खादन्ति छात्रः क्रीडति छात्राः क्रीडन्ति अस्तु तरति बहुवचने इदानीम् अहम् एकवचनं वदामि भवन्तः बहुवचनं वदन्तु सर्वक्रियापदानाम् अभ्यासं वयं कुर्मः एकवारम् अस्तु आम् आम् क्रमशः भवन्तः वदिष्यन्ति गिरिजा गहलोत भगिनी खादति खादन्ति अस्तु गोविंद कुमार मिश्रा महोदय वाक्यं वदतु क्रीडति एकवचनं बहुवचनस्य महोदय किम् एकवारं पुनः वदतु क्रीडति इति क्रियापदं योजयित्वा एकं वाक्यं वदतु यथा छात्रः क्रीडति छात्राः क्रीडन्ति अस्तु ध्वनिः न आगच्छति महोदय मम पार्श्वे अस्तु भवान् शृणोतु एकवारं न हेमराज महोदय तरति बहुवचनस्य वाक्यं वदतु हेमराज महोदय तरिष्यन्ति तरन्ति तरति इति बहुवचनं भवति तरन्ति ज्योति पारिक भगिनी धावति बहुवचने किं भविष्यति धावन्ति ज्योति पारिक कक्षा बालकः धावति बालकः धावन्ति बालकाः धावन्ति अब आप लोगों को एक वचन का और बहुवचन के दो वाक्य बनाने हैं ना जैसे धावति बालकः धावन्ति बालकाः धावन्ति लाइन से ये जो क्रियापद है ना इनको बनाते हुए चलने में जिनका नाम बोलूंगा उन हेमराज महोदय चलति चलन्ति वाक्यं वदतु सम्पूर्णं ते चलन्ति सः चलति ते चलन्ति वाक्यद्वयं वक्तव्यं कुनिका गोस्वामी पतति पत्रं पतति पत्राणि पतन्ति आम् बहु उत्तमं ललिता सेनी धरति कृषकः धरति कृषकाः धरन्ति। आम् धरति इत्युक्ते धारण करणे कृषकः वस्त्रं धरति कृषकाः सभी अपने माइक म्यूट करेंगे मैं जिससे पूछूंगा वही बोले निशी अरोरा महाभागा हसति हसति बालकाः हसन्ति। बालकाः हसन्ति आम् उत्तमं बहुत अटति ओम प्रकाश महोदय अहम् अटन्ति वयम् अटन्ति अहम् अटति वयम् अटन्ति
अहम् अटामि वयम् अटामः इदानीम् अटा- अहं वयम् अस्य न छात्रः अटति छात्राः अटन्ति अटन्ति अटन्ति। इत्युक्ते भ्रमणं कुर्वन्ति अस्तु पवन महोदयः निन्दति पवन मदा महोदय निन्दति जी मेरे को स्क्रीन नहीं दिख रहा। हाँ एक निमिषं निन्दति जी, स निन्दति ते ते निन्दन्ति निन्दन्ति आम् ते निन्दन्ति। ते निन्दन्ति समं प्रदीप कुमार महोदय कथयति एकवचनं भवति। स कथयति ते कथयन्ति। आम् भिन्नं भिन्नं वाक्यस्य प्रयासं कुर्वन्तु ना अलग अलग और भी बोलने का प्रयास करो उससे सभी का अभ्यास होता जाएगा। रामः कथयति ते जनाः कथयन्ति। कथयन्ति आम् बहु उत्तमं प्रीति भगिनी उत्पतति प्रीति अभी मेरा स्क्रीन अभी बिजी है। सम्भवतः नेटवर्क समस्या अस्ति भवत्याः ध्वनिः सम्यक् न आगच्छति। नेटवर्क समस्या। अस्तु अस्तु भवती शृणोतु प्रिया चौधरी भगिनी भवती वदतु उत्पतति उत्पतति उत्पतन्ति आम् वाक्यं वदतु छात्रः उत्पतति छात्राः उत्पतन्ति आम् बहु उत्तमं प्रिया कुमावत भगिनी अनुभवति छात्र अनुभवति छात्राः अनुभवन्ति बहु उत्तमं राजेंद्र सिंह महोदय कर्तयति राजेंद्र सिंह कर्तयति एकवचनस्य बहुवचनस्य वाक्यद्वयं वदतु। छात्रः कर्तयति छात्राः कर्तयन्ति। आम् बहु उत्तमं रेखा जैन महाभागा चालयति छात्रा चालयति छात्राः चालयन्ति। आम् छात्रः चालयति छात्राः चालयन्ति। अस्तु रेणु शर्मा पाठयति छात्रः पाठयति छात्राः पाठयन्ति। शिक्षकः पाठयति शिक्षकाः पाठयन्ति छात्रः अपि पाठितुं शक्नोति अनुजान्। अस्तु एकम् अत्र एकः अस्ति रु एड् इति लिखितमस्ति RU AD यस्य अहं नाम न जानामि भवान् वदतु। हाँ सर रूपाली रूपाली भगिनी अस्तु अस्तु अहं लिखामि भवती उद्घाटयति अस्य वदतु उद्घाटयति। अच्छा सः आपणम् उद्घाटयति आम् ते आम् आपणः उद्घाटयन्ति ते आपणम् उद्घाटयन्ति। अस्तु धन्यवादः। सीमा राठौर भगिनी स्मारयति रामः स्मारयन्ति अस्तु रामः स्मारयन्ति छात्राः स्मारयन्ति। इदानीं भवन्तः सर्वे पश्यन्तु स्थापयति स्थापयन्ति धारयति धारयन्ति। अहम् एतत् PDF भवतां वाट्सप् समूह मध्ये प्रेषितवान् तर्हि भवन्तः अभ्यासं कुर्वन्तु। अत्र 62 क्रियापदानि सन्ति। कति क्रियापदानि 62। वयं सामान्यजीवने येषां क्रियापदानां प्रयोगं कुर्मः ताः अत्र सन्ति। अत्र भवन्तः पश्यतुं शक्नुवन्ति खादति क्रीडति अत्र आङ्ग्लभाषायां लिखितमस्ति इट्स् प्ले। तर्हि अस्य अभ्यासः अवश्यमेव कुर्वन्तु। संस्कृतसम्भाषणार्थम् एतेषाम् आवश्यकं बहु आवश्यकम्। अस्तु अग्रे चलामः। एकवचनं बहुवचनं पठति पठन्ति लिखति लिखन्ति। इदानीम् उत्तमपुरुषस्य प्रयोगं कुर्मः। अहं पठामि वयं पठामः वयं पठामः। अहं लिखामि वयं
लिखामः। अहं गीतं गायामि, वयं गीतं गायामः, वयं गीतं गायामः। अहं चलचित्रं पश्यामि, अहं चलचित्रं पश्यामि, वयं चलचित्रं पश्यामः, वयं चलचित्रं पश्यामः। अस्तु, पुनः अभ्यासं कुर्मः। अहम् एकवचनं वदामि, भवन्तः अहं यं पृच्छामि सः बहुवचनं वदतु। अहं वाक्यं वदामि। सौरभ पारीक महोदय, सौरभ पारीक भवान् वदतु। अहं वाक्यं वदामि, बहुवचने किं भविष्यति? वयं वाक्यं पश्यामि। वदामः, वयं वाक्यं वदामः। अहं वदामि, वयं वदामः। मी मः। अस्तु, सुनीता शर्मा। अहं प्रश्नं पृच्छामि, अहं प्रश्नं पृच्छामि। नमो नमः महोदय। वयं प्रश्नं पृच्छामः। वयं प्रश्नं पृच्छामः। बहु उत्तमं। सुरेश चौधरी महोदय। अहं वस्तु नयामि, नयामि मतलब ले जाना। अहं वस्तु नयामि। सुरेश चौधरी महोदय भवान् वदतु। बहुवचने वयं वस्तु नयामः। वयं वस्तु नयामः। अस्तु, यशस्वी पारीक। अहं दुःखं त्यजामि, अहं दुःखं त्यजामि। बहुवचने किं भविष्यति? संभवतः नास्ति। वयं दुःखं त्यजामः। अहं पतामि, वयं पतामः। पतामि, पतामः। गच्छामि, गच्छामः। लिखामि, लिखामः। एवं प्रकारेण वयम् उत्तमपुरुषस्य वाक्यानि वदामः। ज्ञातवन्तः भवन्तः? अहं पठामि, वयं पठामः। अहं लिखामि, वयं लिखामः। तर्हि भवन्तः अपि अभ्यासं कुर्वन्तु एवमेव। भवान् लिखतु, भवन्तः लिखन्तु। भवान् पठतु, भवन्तः पठतु। यदा वयम् आज्ञां ददामः तो तु अस्य स्थाने अन्तु इति योजयामः। भवान् पठतु, भवन्तः पठन्तु। भवान् पश्यतु, भवन्तः पश्यन्तु। भवान् वदतु, भवन्तः वदन्तु। अस्तु, भवान् प्रश्नं पृच्छतु। आचार्य महोदय भवान् वदतु। भवान् प्रश्नं पृच्छतु, बहुवचने किं भविष्यति? भवन्तः प्रश्नं पृच्छन्तु। भवन्तः प्रश्नं पृच्छन्तु। बहु उत्तमं। भवान् नयतु। अंजलि कुशवा भगिनी, बहुवचने किं भविष्यति? भवन्तः नयन्तु। भवन्तः नयन्तु। उत्तमं। धर्मेन्द्र महोदय, भवान् त्यजतु। बहुवचने किं भविष्यति? भवान् त्यजयन्ति। भवन्तः त्यजन्तु। भवन्तः त्यजन्ति। भवन्तः त्यजयन्ति। आमाम्, आरती भगिनी अस्ति। अस्तु, भवान् त्यजतु, भवन्तः त्यजन्तु। सरोज महाभागा, भवान् पततु। भवन्तः पतन्तु। भवन्तः पतन्तु। तर्हि भवन्तः अवगतवन्तः? आप सभी को समझ में आ गया ना? भवान्, भवन्तः, भवती, भवत्यः, भवती लिखतु, भवत्यः लिखन्तु। एवं एकवचनं बहुवचनस्य वयम् अभ्यासं कुर्मः। अस्तु, एकनिमेषम्। आम्, इदानीं वयं किञ्चित् अन्यम् अभ्यासं कुर्मः। अस्तु, भवन्तः ध्यानपूर्वकं शृण्वन्तु। अद्य अहं स्वदिनचर्यां वदामि। अहं स्वदिनचर्यां वदामि। भवन्तः ध्यानपूर्वकं शृण्वन्तु। पुनः अहं यं पृच्छामि सः वदतु। गतदिवसे वयं समयस्य अभ्यासं कृतवन्तः। कः समयः? भवन्तः सर्वे सम्यक्तया उक्तवन्तः। तर्हि इदानीं शृण्वन्तु। अहं प्रातः
पंचवादने उत्तिष्ठामि। अहं प्रातः पंचवादने उत्तिष्ठामि। अहं षड्वादने स्नानं करोमि। अहं प्रातः षड्वादने स्नानं करोमि। अहं प्रातः सार्धषड्वादने संध्यां करोमि। अहं प्रातः सार्धषड्वादने संध्यां करोमि। अस्तु, तर्हि आचार्य महोदय, भवान् प्रातः कति वादने उत्तिष्ठति? अहं पञ्चवादने उत्तिष्ठामि। अस्तु, धन्यवादः। ओम प्रकाश महाभागः, भवान् प्रातः कति वादने उत्तिष्ठति? अहं प्रातः सपादपञ्चवादने उत्तिष्ठामि। आम्, बहु उत्तमं। प्रिया कुमावत भगिनी, भवती प्रातः कति वादने स्नानं करोति? अहं प्रातः 8 वादने स्नानं कृतवती। अस्तु, अद्य वर्तमानकालस्य वाक्यानि वदन्तु। अस्तु। आं महोदय। अहं प्रातः 8 वादने अल्पाहारं स्वीकरोमि। अहं प्रातः 8 वादने अल्पाहारं स्वीकरोमि। अस्तु, दुर्गेश जोशी महोदय, भवान् कति वादने अल्पाहारं स्वीकरोति? भवतः ध्वनिः सम्यक्तया न आगच्छति। अस्तु, अहं प्रातः 11 वादनम् अल्पाहारं करोमि। भवान् 11 वादने अल्पाहारं करोति। 11 वादने तु भोजनमेव करणीयम्। अस्तु, अहं 9 वादने भोजनं करोमि। अहं 9 वादने भोजनं करोमि। गिरिजा गहलोत भगिनी, भवती कति वादने भोजनं करोति? अहम् 1 वादने भोजनं करोमि। भवती मध्याह्ने 1 वादने भोजनं करोति वा? अहं तु बहु शीघ्रमेव भोजनं करोमि। अस्तु, अहं प्रातः 10 वादने विद्यालयं गच्छामि। अहं प्रातः 10 वादने विद्यालयं गच्छामि। गोविंद कुमार मिश्रा महाभाग, भवान् कति वादने विद्यालयं गच्छति? अहं 7 वादने विद्यालयं गच्छामि। भवान् तु प्रातः एव विद्यालयं गच्छति। अस्तु, आं महोदय। अहं विद्यालये छात्रान् पाठयामि। अस्तु, हेमराज महोदय, भवान् किं करोति? अहं विद्यालयमध्ये छात्रान् पाठयामि। भवान् अपि छात्रान् पाठयति वा? आम्, अहं महोदय। बहु उत्तमं। भवान् कुतः अस्ति? भवतः अहम् ग्रामः? अल्वर्ते अस्मि। अल्वर्ते अस्ति। अहं पुनः 4 वादने स्वगृहम् आगच्छामि। अस्तु, अहं सायंकाले 4 वादने एव समाचारपत्रं पठामि। प्रातः समयः न भवति, तर्हि अहं किं करोमि? सायंकाले एव समाचारपत्रं पठामि। ज्योति पारिक भगिनी, भवती कदा समाचारपत्रं पठति? कति वादने? अथवा न पठति? कमपि वदतु। न पठति। न पठ। अस्तु, भवती कति वादने विद्यालयं गच्छति? अहं 10 वादने महाविद्यालयं गच्छामि। अस्तु, पठनार्थम् अथवा पाठनार्थं? पठनार्थं। पठनार्थं गच्छति। अस्तु, अहं सायं 4:30 फलरसं पिबामि। फलरसं जानन्ति भवन्तः? फलस्य रसः, फलरसः, ज्यूस् इति वयं वदामः। ज्यूस्। पुनिका गोस्वामी भगिनी, भवती कति वादने फलरसं पिबति अथवा दुग्धं? महोदय, अहं कदापि न पिबामि। भवती कदापि फलरसं न पिबति वा? फलरसं आवश्यकं जीवनाय। आम्, आवश्यकम् फलरसम् आवश्यकम्। अस्ति। अस्तु, तर्हि भवती दुग्धं पिबति वा? आम्, प्रातःकाले पिबामि, रात्रिकाले पिबामि। तर्हि तु फलरसस्य आवश्यकता नास्ति। बहु उत्तमम्। अहं सायंकाले
षड्वादने पुनः सन्ध्यावन्दनं करोमि, ईश्वरस्य अर्चां करोमि। ललिता सेनी भगिनी, भवती कदा ईश्वरस्य अर्चां करोति? अहं सायंकाले 6:00 करोमि। अस्तु, भवती अपि करोति वा? उत्तमम्। अहं रात्रिकाले 9 भोजनं करोमि। कक्षा चलति 8तः 9 चेत् 9 भोजनं करोमि। निश्यरोरा भगिनी, भवती कति वादने भोजनं करोति? अहं रात्रि 7:00 भोजनं करोमि। 7:00 भोजनं करोमि। उत्तमं, 7 भोजनं करोति। उत्तमम्। ओम प्रकाश महाभागः, भवान् कति वादने भोजनं करोति सायंकाले? अहं सायंकाले 7 भोजनं करोमि। उत्तमम्। अस्तु, पवन मदान महाभागः, भवान् सायंकाले कति वादने भोजनं करोति? अहं सायंकाले 8:30 भोजनं करोमि। आम्, उत्तमम्। पूजा गुर्जर भगिनी, अहं सायंकाले 6:30 भ्रमणं करोमि। भवती कति वादने भ्रमणं करोति संपूर्ण दिवसे? पूजा गुर्जर अस्ति कक्षायाम्? अहं 5:00 भ्रमणं करोमि। प्रातः अथवा सायंकाले? प्रातः। प्रातः करोति, आं, बहु उत्तमम्। अहं तु प्रातः व्यायामं करोमि, सायंकाले किञ्चित्। प्रिया चौधरी भगिनी, भवती कति वादने व्यायामं करोति? अहं प्रातःकाले 6:30 व्यायामं करोमि। व्यायामं करोति वा? बहु उत्तमम्। प्रिया कुमावत भगिनी, भवती कति वादने शयनं करोति? अहं 9 शयनं करोमि। भवती 9 शयनं करोति, बहु उत्तमम्। अहं रात्रिकाले 10 शयनं करोमि। राजेंद्र सिंह महोदय, भवान् कति वादने शयनं करोति? अहं रात्रिकालीन 10 वादने शयनं करोमि। आम्, बहु उत्तमम्। अस्तु, ये चेट् मध्ये किमपि लिखन्ति ते श्रवणं कुर्वन्तु, अन्यथा इदानीं भवन्तः लिखितुं न शक्नुवन्ति। श्रवणं करोतु इदानीम्। अहं प्रातः 5 उत्तिष्ठामि। राजेंद्र सिंह महोदय, भवान् कति वादने उत्तिष्ठति? अहं 6 उत्तिष्ठामि प्रातः। अस्तु, रेखा जैन, अहं प्रातःकाले 7 उत्तिष्ठामि। बहु उत्तमं, भवती बहु विलम्बेन उत्तिष्ठति। प्रातः शीघ्रमेव उत्तिष्ठन्तु। अस्तु, 6 तु अवश्यमेव उत्तिष्ठन्तु। अहं 6:30 जागरणं करोमि। 6:30 करोति वा? अस्तु, अहं मध्याह्ने 12 किञ्चित् विश्रामं करोमि। रेखाजीन् भगिनी, भवती दिवसे कति वादने विश्रामं करोति? रेखाजीन् भगिनी। सर समझ में नहीं आ रहा है थोड़ा सा ये। अस्तु, विश्राम। अहं दिवास्वप्नं न करोमि आचार्य। दिवास्वप्नं न करोति, बहु उत्तमम्। दिवास्वप्नं न करोतु, किञ्चित् यदि विश्राम आवश्यकः। अहं दिवस विश्राम न करोमि। अस्तु, सम्पूर्ण दिवसे भवती परिश्रमं करोति, बहु उत्तमम्। हाँ, दिवसे निद्रा न स्वीकरणीया, परन्तु यदि न निद्रा स न करोमि। अस्तु, धन्यवादः। एवं प्रकारेण वयं स्वदिनचर्यां वक्तुं शक्नुमः। एवं प्रकारेण वयं स्वदिनचर्यां वक्तुं शक्नुमः। भवन्तः सर्वे स्व दिनचर्यां लिखितुं शक्नुवन्ति वा? आप सभी अब अपनी अपनी दिनचर्या लिख सकते हैं वर्तमान काल में। जैसे मैं सुबह 5 बजे उठती हूँ। अहम प्रातः 5 उत्तिष्ठामि अथवा जागरणं करोमि। तत्पश्चात् इदानीं शृण्वन्तु, अहं सम्पूर्ण दिनचर्यां वदामि। तत्पश्चात् भवन्तः अपि तथैव लिखन्तु।
अहं प्रातः 5 उत्तिष्ठामि। तत्पश्चात् अहं जलं पिबामि। तत्पश्चात् अहं दन्तधावन आदि कार्यं करोमि। दन्तधावनं करोमि। दन्तधावनं जानन्ति भवन्तः? ब्रश। आम्। तत्पश्चात् अन्य कार्यं कृत्वा अहं व्यायामं करोमि। अहं प्रातः 6 7 व्यायामं करोमि। वादन्तः पर्यन्तं 5 6 तः पर्यन्तं को मैं और भी सिखाऊंगा, परंतु इदानीमपि वयं प्रयोगं कर्तुं शक्नुमः। अहं 7 स्नानं करोमि। 7 8 सार्ध 8 पर्यन्तं पूजा आदि कार्यं करोमि। 8 पादोनदशवादन पर्यन्तं सार्ध 9 पर्यन्तं किञ्चित् अध्ययनं करोमि। पुनः सार्ध 9 अहं भोजनं करोमि। पादोनदशवादने अहं पाठनार्थं विद्यालयं गच्छामि। तत्र छात्रान् पाठयामि। अहं 4 पुनः गृहम् आगच्छामि। गृहम् आगत्य अहं किञ्चित् अल्पविश्रामं स्वीकरोमि। अहं 5 6 पर्यन्तं स्वाध्यायं करोमि। अहं 6 7 पर्यन्तं पुनः संध्यावन्दनं करोमि। 7 पुनः 8 अहं कक्षायाम् आगच्छामि। 8 कक्षायाम् आगच्छामि। 8 9 पर्यन्तं भवतः सर्वान् पाठयामि। 9 10 पर्यन्तं भोजनं करोमि। किञ्चित् भ्रमणं करोमि। 10 शयनं करोमि। एषा मम दिनचर्या। एवमेव भवन्तः अपि स्वदिनचर्यां प्रयासं कृत्वा चिन्तनं कृत्वा लिखन्तु। भवन्तः सर्वे लिखितुं शक्नुवन्ति वा? आं महोदय। महोदय अहम् अत्र वदामि मम दिनचर्या। आं वदतु। अस्तु। अहं प्रातःकाले 6 उत्तिष्ठामि। तत्पश्चात् अहं स्वकीय दैनिककार्यं करोमि। 7 अहं स्वकीय मातुः सहायतायां करोमि। जनन्याः सहायतां करोमि। मातुः अपि सार्ध 7 अहं स्नानं करोमि। 8 अहं भोजनं करोमि। तत्पश्चात् 9 3 पर्यन्तम् अहं विद्यालयं पठनार्थं गच्छामि। आम्, उत्तमम्। 3 4 अहं गृहम् आगच्छामि। 4 5 पर्यन्तम् अहं किञ्चित् विश्रामं करोमि। 5 7 पर्यन्तम् अहं मम मातुः गृहस्य कार्यं सहायतां करोमि। 7 पर्यन्तम् अहं दूरवाणीं चालयामि। चालयामि। दूरवाणीमपि आवश्यकमस्ति। आं महोदय। 8 9 मध्ये अहं कक्षायाम् आगमिष्यामि। आगच्छामि। क्षम्यताम्। 9 सार्ध 9 पर्यन्तम् अहं भोजनं करोमि। तत्पश्चात् अहं किञ्चित् पठित्वा शयनं करोमि। अस्तु, सर्वेषां दिनचर्यां तु अद्य अहं श्रोतुं न शक्नोमि, परन्तु भवन्तः सर्वे प्रयासं कुर्वन्तु।
सर्वे स्वस्वदिनचर्यां लिखन्तु प्रातः आरभ्य रात्रिकाले शयनपर्यन्तं भवन्तः कति वादने किं किं करोति। ग्रुप मध्ये प्रेषयन्तु सर्वेषां स्वकीय दिनचर्या। ग्रुप मध्ये तु इदानीं मम अनुमतिः नास्ति, भवन्तः मम कृते प्रेषयन्तु। मम दूरवाणी संख्या अस्ति ग्रुप मध्ये, तर्हि भवन्तः लिखित्वा हस्तेन स्वस्वदिनचर्यां प्रेषयन्तु। अहं परीक्षणं कृत्वा वदिष्यामि कुत्र किं किं परिवर्तनं करणीयम्। आप लोग मुझे निजी रूप से फोटो खींच के लिख करके भेजेंगे। प्रातः सुबह से लेकर के सोने तक आपकी दिनचर्या, आप कितने बजे क्या क्या करते हो। अहं 5 उत्तिष्ठामि। एवं प्रकारेण वयम् अभ्यासं कुर्मः चेत् सम्भाषणं शीघ्रम् आगच्छति। तो प्रथमं वयं वर्तमानकाले दिनचर्यायां शिष्यामः, तत्पश्चात् भविष्यकाले मैं कल इतने बजे उठूँगा, अहं श्वः प्रातः 5 उत्थास्यामि, तत्पश्चात् भोजनं करिष्यामि, तस्यापि वयं अभ्यासं करिष्यामः। भूतकालस्य दिनचर्याम् अहं गतदिवसे 5 उत्तिष्ठवान् अथवा उत्तिष्ठवती, अहं भोजनं कृतवती। तो भूतकालस्य भविष्यकालस्य दिनचर्यायाः अभ्यासं वयम् अनन्तरं करिष्यामः। अद्य तु केवलं वर्तमानकालस्य एव दिनचर्यां भवन्तः लिखित्वा प्रेषयन्तु। भवन्तः कर्तुं शक्नुवन्ति सर्वे? अस्तु, एतत् गृहकार्यम्। अद्यतनं कार्यम् एतदेव वर्तते भवतां कृते। भवन्तः सर्वे प्रातः आरभ्य सायङ्कालपर्यन्तं दिनचर्यां लिखित्वा मम पार्श्वे प्रेषयतु। अस्तु, किञ्चित् इतोपि वयं पठामः। अद्य कः वासरः? अद्य शुक्रवासरः। अद्य कः वासरः? अद्य शुक्रवासरः। श्वः शनिवासरः। श्वः शनिवासरः। अद्य शुक्रवासरः। श्वः शनिवासरः। अद्य शुक्रवासरः। ह्यः गुरुवासरः। ह्यः गुरुवासरः। ह्यः गुरुवासरः। अस्तु, शृण्वन्तु ध्यानपूर्वकम्। अद्य शुक्रवासरः। श्वः शनिवासरः। ह्यः गुरुवासरः। अस्तु, अंजलि भगिनी, श्वः कः वासरः? अंजलि, श्वः शनिवासरः अस्ति। उत्तमं, भविष्यति। उत्तमं। सरोज भगिनी, ह्यः कः वासरः आसीत्? ह्यः मुझे समझ नहीं आया। ह्यः मतलब पिछले कल। ये गुरुवासरः। गुरुवासरः। यह गुरुवासरः। अस्तु, हाँ। आरती भगिनी, दुर्गेश जोशी महोदय, अद्य कः वासरः अस्ति? अद्य शुक्रवासरः अस्ति। अद्य शुक्रवासरः अस्ति। श्वः शनिवासरः अस्ति। ह्यः गुरुवासरः अस्ति। अस्तु, अद्य श्वः ह्यः। अस्तु, एतावदेव पर्याप्तं। श्वः वयं, श्वः मतलब आने वाले कल, श्वः वयं परश्वः, परपरश्वः, परह्यः, परप्रह्यः एतेषामपि अभ्यासं करिष्यामः। एकां लघुवीं कथां श्रावयित्वा पुनः वयं कक्षायाः पिधानं करिष्यामः। एक निमेषम्। तावत्पर्यन्तं भवन्तः एकं श्लोकं शृण्वन्तु। एकं श्लोकम् अस्ति बहु उत्तमं। विद्या विवादाय धनं मदाय शक्तिः परेषां परपीडनाय फलस्य साधोर्विपरीतमेतत् ज्ञानाय दानाय च रक्षणाय। ये खलाः सन्ति, दुष्टाः सन्ति, तेषां विद्या किमर्थं भवति? विद्या विवादाय, तेषां विद्या विवादाय अस्ति। विद्या विवादाय धनं मदाय। यदि दुष्टानां पार्श्वे धनम् आगच्छति चेत् धनं किमर्थं भवति? तेषां मदाय,
मद इत्युक्ते अभिमानाय, विद्या विवादाय धनं मदाय शक्तिः परेषां परिपीडनाय। यदि तेषां पार्श्वे बहुबलं भवति, शक्तिः भवति, ते किं कुर्वन्ति? अन्येषां पीडनं कुर्वन्ति। परन्तु यदि साधु भवति तो साधोः पुरुषस्य किं भवति? विद्या ज्ञानाय, धनम दानाय, शक्ति पररक्षणाय। हिंदी में अर्थ ये है, सज्जन लोगों के पास, धूर्त लोगों के पास में, दुष्टों के पास में जो विद्या होती है वो विवाद करने के लिए होती है। थोड़ा बहुत पढ़ लेंगे तो वो एक दूसरे से पूछेंगे, लड़ाई करेंगे। उनके पास पैसा आ जाएगा तो वो अभिमान दिखाएंगे, शक्ति आ जाएंगे तो दूसरे को पीटेंगे। लेकिन अगर सज्जन व्यक्ति के पास में विद्या आएगी तो उसका दान करेगा, धन आएगा, विद्या आएगी तो उसको ज्ञान बढ़ाएगा, धन आएगा तो उसका दान करेगा, और यदि शक्ति आएगी तो उससे वो दूसरों की रक्षा करेगा। अस्तु, एकां लघ्वीं कथां शृणुमः, तत्पश्चात् कक्षां विरमामः। तब बहुत लंबे समय। अस्तु, एकः शुकः अस्ति। शुकः एकदा एकस्मिन् वृक्षे उपविशति, तत्र एकं गजं पश्यति। सः गजः तत्र शयनं करोति। शुकः चिन्तयति यत् अहं परिश्रान्तं कारयामि। परिश्रान्त इत्युक्ते परेशान, मैं इसको परेशान करूँगा। अहम् एतं परिश्रान्तं कारयामि। सः गजस्य उपरि आगत्य तत्र चञ्चूप्रहारं कृत्वा पुनः गच्छति। गजः क्रोधं करोति, मूर्खः भवान् एवं कथं करोति? शुकः हसति। गजः चिन्तयति, मूर्खः खलु एषः, अहं तु पुनः शयनं करोमि। शुकः चिन्तयति, अहं पुनः परिश्रान्तं कारयामि। पुनः आगत्य शिरस्य उपरि पुनः प्रहारं करोति, चञ्चूप्रहारं, पुनः उपरि गच्छति। गजः चिन्तयति, एषः बहु धूर्तः शुकः खलु, तर्हि हसति उपरितः, तर्हि किं करोमि इति विचिन्त्य गजः ततः गच्छति। शुकः बहु प्रसन्नः भवति, अहं गजं परिश्रान्तं कृतवान्। गजः अपि शुकस्य कृते दण्डनाय एकम् उपायं विचारयति। सः एकस्मिन् सरोवरे प्रविशति। शुकः अपि तत्र आगच्छति। शुकः तत्र गत्वा पुनः गजस्य उपरि प्रहारं करोति। गजः स्वतुण्डमध्ये जलं स्वीकृत्य शुकस्य उपरि पातयति। एवं शुकः जलस्य अधः पतति, रोदनं करोति, मां रक्षतु, मां रक्षतु, मां रक्षतु। गजः हसति, भवान् एवमेव कृतवान्, परन्तु भवान् लघु अस्ति, अहं दीर्घतमम् अस्ति, चिन्ता मास्तु, परन्तु एवं कदापि न करोतु। अस्तु, अतः परिहासः अधिकः न करणीयः, अस्य कथायाः तात्पर्यः। भवन्तः कथायाः अर्थं ज्ञातवन्तः खलु? आप लोगों को कथा का अर्थ समझ में आया? आम महोदय। आम महोदय। अस्तु, धन्यवादः। तर्हि अद्य वयम् अधुना एव विश्रामं कुर्मः। श्वः पुनः वयम् 8:00 मिलामः, इतोपि अभ्यासं करिष्यामः। अस्तु, कल्याण मंत्रं वदामः सभी मिलित्वा। नमो नमः महोदय। कल्याण मंत्र बोलेंगे सभी। नमो नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् अस्तु, धन्यवादः। पुनः मिलामः। नमो नमः। नमो नमः। नमो नमः। नमो नमः।
नमो नमः महोदय। नमो नमः।